स्वधायस्तोत्रम् ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासे त्वं स्वधा गोपी गोलोको राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापाद् गोलोकाद्विश्वमागता कृष्णाश्लिष्टा तस्य दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता कृष्णालिङ्गनपुण्येन समभूद्वह्निकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीद्राधिका सखी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापाद् गोलोकाद्विश्वमागता कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्त्रिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा सा ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रदददौ तामेव कमलाननां तां सम्प्राप्य युयुस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीब्रह्मवैवर्ते महापुराणे नरनारायणसंवादे स्वधास्तोत्रं सम्पूर्णम्। व्यासकृतं पितृस्तोत्रम्। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः।
पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनाः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्य यः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धचित्युक्तवेजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशेदति यत्नात्तु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखे भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति बृहद्धर्मपुराणे पितृमातृभक्तिर्नाम व्यासप्रोक्तं पितृस्तोत्रं संपूर्णम्। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव। श्रीमद्भगवद्गीता पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखामश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः।
तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणे निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाते वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठायं मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्तव्यय ईश्वरः यस्माक्षरमतीतोऽहमक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ एतद् बुद्धा बुद्धिमानः स्यात् कृतकृत्यश्च भारत। ओं तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। स्वधायिस्तोत्रम् ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे।
नित्यानित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणाम् पुरासे त्वं स्वधा गोपी गोलोको राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका शापाद् गोलोकाद्विश्वमागता कृष्णाश्लिष्टा तस्य दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता कृष्णालिङ्गनपुण्येन समभूद्वह्निकामिनी पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात् या सुशीलाभिधा गोपी पुरासीद्राधिका सखी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ता सा च तच्छापाद् गोलोकाद्विश्वमागता कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता गोप्यो बभूवुस्त्रिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया इत्येवमुक्त्वा सा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रदददौ तामेव कमलाननां तां सम्प्राप्य युयुस्ते च पितरश्च प्रहर्षिताः स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीब्रह्मवैवर्ते महापुराणे नरनारायणसंवादे स्वधास्तोत्रं सम्पूर्णम्। व्यासकृतं पितृस्तोत्रम्। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनाः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धचित्युक्तवेजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशेदति
यत्नात्तु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितम् नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखे भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति बृहद्धर्मपुराणे पितृमातृभक्तिर्नाम व्यासप्रोक्तं पितृस्तोत्रं संपूर्णम्। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव। श्रीमद्भगवद्गीता पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखामश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाते वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठायं मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं
विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्तव्यय ईश्वरः यस्माक्षरमतीतोऽहमक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ एतद् बुद्धा बुद्धिमानः स्यात् कृतकृत्यश्च भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। स्वधायिस्तोत्रम् ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासे त्वं स्वधा गोपी गोलोको राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापाद् गोलोकाद्विश्वमागता। कृष्णाश्लिष्टा तस्य दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरा सिद्राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा।
तस्याः शापेन साध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन समभूद्वह्निकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरा सिद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापाद्गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्त्रिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा सा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रदददौ तामेव कमलाननाम्। तां सम्प्राप्य युयुस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीब्रह्मवैवर्ते महापुराणे नरनारायण संवादे स्वधा स्तोत्रं सम्पूर्णम्। व्यासकृतं पितृस्तोत्रम्। व्यास उवाच। माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजनाः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद् गतिः। जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेशं पितरं चानुतप्य यः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतम्। जपादिविफलं तत्र दग्धचित्युक्तवेजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदति। यत्नात्तु पितरं यस्तु कियत्पुण्यं च कारयेत्। स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम्। शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितम्। नाभिपद्मोद्भवो येन तुष्टाव पितरं सतम्। ब्रह्मोवाच। ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च। सुखदाय प्रसन्नाय सुप्रीताय महात्मने। सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने। सर्वतीर्थावलोकाय करुणासागराय च। नमः सदा सुतोषाय शिवरूपाय ते नमः। सदा पराधक्षमिणे सुखाय सुखदाय च। दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानं तपोहोम जपादि यस्य दर्शनम्। महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रमाणस्तवनात्
शतकोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितम्। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखे भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। बृहद्धर्मपुराणे पितृमातृभक्तिर्नाम व्यासप्रोक्तं पितृस्तोत्रं संपूर्णम्। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव। श्रीमद्भगवद्गीता पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखामश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा। ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी। निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्गच्छन्त्यमूढाः पदमव्ययं तत्। न तद्भासयते सूर्यो न शशाङ्को न पावकः। यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः। मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः। गृहीत्वैतानि संयाते वायुर्गन्धानि वाशयात्। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च। अधिष्ठायं मनश्चायं विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं। विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं। यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः। यदादित्यगतं तेजो जगद्भासयतेऽखिलं। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। गामाविश्य च भूतानि धारयाम्यहमोजसा। पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। सर्वस्य चाहं हृदि सन्निविष्टो। मत्तः स्मृतिर्ज्ञानमपोहनं च। वेदैश्च सर्वैरहमेव वेद्यो। वेदान्तकृद्वेदविदेव चाहम्। द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च। क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते।
उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्तव्य य ईश्वरः यस्माक्षरमतीतोऽहमक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ एतद् बुद्धा बुद्धिमानः स्यात् कृतकृत्यश्च भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। स्वधायिस्तोत्रम् ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासे त्वं स्वधा गोपी गोलोको राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापाद् गोलोकाद्विश्वमागता कृष्णाश्लिष्टा तस्य दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता कृष्णालिङ्गनपुण्येन समभूद्वह्निकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीद्राधिका सखी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापाद् गोलोकाद्विश्वमागता कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्त्रिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा सा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः।
तदा पितृभ्यः प्रदददौ तामेव कमलाननां तां सम्प्राप्य युयुस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीब्रह्मवैवर्ते महापुराणे नरनारायणसंवादे स्वधास्तोत्रं सम्पूर्णम्। व्यासकृतं पितृस्तोत्रम्। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजनाः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः। जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धचित्युक्तवेजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावशेदति। यत्नात्तु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम्। शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं सतं। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानं तपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखे भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति बृहद्धर्मपुराणे पितृमातृभक्तिर्नाम व्यासप्रोक्तं पितृस्तोत्रं सम्पूर्णम्। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव। श्रीमद्भगवद्गीता 15 अध्यायः
श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखामस्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाते वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठायं मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्तव्यय ईश्वरः यस्माक्षरमतीतोऽहमक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमम् स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ एतद् बुद्धा बुद्धिमानः स्यात् कृतकृत्यश्च भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। स्वधायिस्तोत्रम् ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्।
स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासि त्वं स्वधा गोपी गोलोको राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापाद् गोलोकाद्विश्वमागता कृष्णाश्लिष्टा तस्य दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरा सिद्राधिका सखी रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन साध्वस्ता गोलोकाद्विश्वमागता कृष्णालिङ्गनपुण्येन समभूद्वह्निकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरा सिद्राधिका सखी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापाद् गोलोकाद्विश्वमागता कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्त्रिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा सा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रदददौ तामेव कमलाननां तां सम्प्राप्य युयुस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीब्रह्मवैवर्ते महापुराणे नरनारायणसंवादे स्वधा स्तोत्रं सम्पूर्णम्। व्यासकृतं पितृस्तोत्रम्। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजनाः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः।
एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः। जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेशं पितरं चानुतप्य यः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धचित्युक्तवेजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसेदति। यत्नात्तु पितरं यस्तु कियत्पुण्यं च कारयेत्। स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम्। शृणु वक्षे पितुः स्तोत्रं विष्णवे ब्रह्मणोदितम्। नाभिपद्मोद्भवो येन तुष्टाव पितरं सतम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च। सुखदाय प्रसन्नाय सुप्रीताय महात्मने। सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने। सर्वतीर्थावलोकाय करुणासागराय च। नमः सदा सुतोषाय शिवरूपाय ते नमः। सदा पराधक्षमिणे सुखाय सुखदाय च। दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानं तपोहोम जपादि यस्य दर्शनं। महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम्। अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च। स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा। न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितम्। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः। सध्रुवं प्रविधायैव प्रायश्चित्तं सुखे भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। बृहद्धर्मपुराणे पितृमातृभक्तिर्नाम व्यासप्रोक्तं पितृस्तोत्रं संपूर्णम्। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव। श्रीमद्भगवद्गीता पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखामश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा। ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी। निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः।
द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्गच्छन्त्यमूढाः पदमव्ययं तत्। न तद्भासयते सूर्यो न शशाङ्को न पावकः, यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः। मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः। गृहीत्वैतानि संयाते वायुर्गन्धानि वाशयात्। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च। अधिष्ठायं मनश्चायं विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं। विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम्। यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः। यदादित्यगतं तेजो जगद्भासयतेऽखिलम्। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। गामाविश्य च भूतानि धारयाम्यहमोजसा। पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। सर्वस्य चाहं हृदि सन्निविष्टो। मत्तः स्मृतिर्ज्ञानमपोहनं च। वेदैश्च सर्वैरहमेव वेद्यो। वेदान्तकृद्वेदविदेव चाहम्। द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च। क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः। यो लोकत्रयमाविश्य बिभर्तव्यय ईश्वरः। यस्माक्षरमतीतोऽहमक्षरादपि चोत्तमः। अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। यो मामेव सम्मूढो जानाति पुरुषोत्तमं। स सर्वविद् भजति मां सर्वभावेन भारत। इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ। एतद्बुद्धा बुद्धिमानः स्यात् कृतकृत्यश्च भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम 15ोऽध्यायः।